किमाशीत श्रीभगवानुवाच प्रजहाति जदा कामान् सर्वान् पार्थमनुगतम् आत्मन्येवात्मना तुष्टः स्थितः प्रज्ञस्ततोक्षते दुःखे शयनोद्विग्नमनः सुखे सुमिगतः स्पृहः वीतरागाभयक्रोधः स्थिताधिर्मुनिरुच्यते यः सर्वत्र न विषेह स्तत्तत प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मङ्गानिव सर्वसः इन्द्रियाणिन्द्रियायथेभ्य तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारश्च देयिनः रसवज्रं रसोऽप्यश्च परं दुष्टान् वर्तते यदतोऽपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आशितमत्परः वसे हि यसन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्या